सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात सभूविष्णु सर्वतस्पृतवाद्यतिष्ठत्वसाङ्गुलम् पुरुष एवेदग्नो सर्वं जद्भूतं जच्च भाव्यं उताम्रे तत्त्वशेषानो जदन्नेनातिरोहति एतापानस्य महिमातो यायाश्च पूर्वः पादोष्य पृषवा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयितपूरुषः पादोस्येह भवत् पुनः ततो भगवन् यकरामत्साशना नशने अभि ततो विराडजाय तद्विराजो अधिपूरुषः उच्यते सूत्रो अजायत चन्द्रमामनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखाद्विरजायत नाभ्या आशीदन्तरिक्षको शीर्षणोर्द्यौः समावर्तत भूकृतिशः श्रोत्रात् तथा लोकान् अकल्पयन् तत्पुरुषेण विका देवा जगन्मतन्वत वसन्तौ शियाशीदाद्यं ग्रीकम इदमः शरद्भिः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा जत्यग्नन्दन्वाना अवद्नन् पुरुषं पशुमा जगनेन जगनामया जन्तदेवा तानि धर्माणि प्रथमान्यासन्ना देहनागं महिमानः स चन्द्रायत्र पूर्वे साध्याः सन्ति देवा नमोस्तु देव्या सविशाल बुद्धये नेत्र येनात्वया भारत तैल पूर्णा દાદા રાધે રાધેનું પૂજન સંપન્ન કરવા આ ફાઉન્ડેશનના પ્રમુખ રોહિતભાઈ નાયણ, એના અર્ધાંગીની દિનારબેન નાયણ અને ઉપપ્રમુખ આર્યન નાયણીને વિનંતી કરીશ કે તેઓ ચતુર્થ દિવસે ભાગવત ભગવાન અને યુવા ભાગવતાચાર્ય પૂજ્ય દિવ્યેશ દાદાનું પૂજન સંપન્ન કરશે.